नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। शंकरं शंकराचार्यं केशवं बादरायणं सूत्रभाष्यकृतो वन्दे भगवन्तौ पुनः पुनः। इतरक्षपणाधिकरणं भोगेन त्वितरे क्षपयित्वा सम्पद्यते। अत्र विषयः तावान् नूतनः कोऽपि नास्ति। उक्त अधिकरणानां फलं तदेव अत्र विचार्यते। अनारब्धकार्ययोः पुण्यपापयोः विद्यासामर्थ्यात् क्षयः उक्तः। अनारब्धकार्ययोः पुण्यपापयोः नाम सञ्चित कर्म यद्यद्वर्तते तस्य सर्वस्यापि ज्ञानसामर्थ्यान् नाशः, आगामिकर्मणाञ्च अश्लेषः उक्तः। भवतु इतरे स्तः खलु इतरे पुण्यपापे आरब्धकार्ये तेषां कथं क्षयः इत्युक्तौ उपभोगेन क्षपयित्वा ब्रह्म सम्पद्यते इति निर्णयः अत्र क्रियते। अत्र विचारादिकं किमपि न क्रियते, यतः केवलं फलाधिकरणम् इदं वर्तते। नाम उक्त कृतस्य सर्वस्यापि विचारस्य इदमेव फलम्। एवञ्च ब्रह्मज्ञानवशात् सर्वस्यापि सञ्चितस्य कर्मणः नाशः, नूतनं कर्म किञ्चित् नागच्छति। एवञ्च आरब्धकर्म यद्यदस्ति तत्सर्वं भोगेन क्षपयित्वा अयं सम्पद्यते इत्येव। तस्य तावदेव चिरं यावन्न विमोक्ष्ये अथ सम्पत्स्ये। तस्य तावानेव कालः ब्रह्मज्ञानिनः अवशिष्टः यावत्पर्यन्तं प्रारब्धकर्मणा न विमोक्ष्ये। उपभोगेन क्षयः यावत्पर्यन्तं प्रारब्धकर्मणो नास्ति तावत्पर्यन्तं तस्य कालः अवशिष्टः। तदनन्तरञ्च सम्पत्स्ये, सत्सम्पत्तिः तस्य भवति इति ब्रह्मैव सन् ब्रह्माप्येति इति च एवमादिश्रुतिभ्यः। अत्र पश्यतु, ब्रह्मैव सन् ब्रह्माप्येति इति। ब्रह्मैव सन् ब्रह्माप्येति इत्यनेन किं सूच्यते इत्युक्तौ ब्रह्मज्ञानवशात् अयं ब्रह्म सञ्जातः। ब्रह्मैव सन् किञ्चित् कालं संसारम् अनुभवति प्रारब्धकर्मक्षयपर्यन्तं। तदनन्तरं ब्रह्मैव सन् ब्रह्म अप्येति इति। अतः ब्रह्मैव सन् ब्रह्माप्येति इत्यस्य सार्थक्यं तदा आगच्छति। एवं रीत्या व्याख्याने सत्येव। ननु सत्यपि सम्यक् दर्शने यथा प्राग्देहपातात् भेददर्शनं विचन्द्रदर्शनन्यायेन अनुवृत्तम् एवं पश्चादपि अनुवर्तेत। भवतु इदानीम् अत्र संशयः मध्ये कश्चन पृच्छति, ब्रह्मज्ञानोत्तरमपि किञ्चित् कालं संस्कारवशात् देहादि संसारभ्रमः अनुवर्तते। ब्रह्मज्ञानं सञ्जातम्, इदं सर्वं मिथ्या इति जानाति सः। मिथ्या इति जानन्नपि कथं शरीरं धरति, लौकिकव्यवहारं कथं करोति ज्ञानी इत्युक्तौ पूर्वतनीन देहसंस्कारवशात् इति वक्तव्यम्। एवञ्च तद्वदेव मोक्षानन्तरमपि कुतो न स्यात् इति प्रश्नः। मोक्षानन्तरमपि संसारानुवृत्तिः कुतो न स्यात् संस्काररूपेण इति चेत् न निमित्ताभावात्। निमित्तस्य क्षयात् तस्य संसारभ्रमानुवृत्तिः नैव भविष्यति। उपभोगशेषक्षपणं हि तत्र अनुवृत्तिनिमित्तं न च तादृशमत्र किञ्चिदस्ति। इदानीं किमस्ति, प्रारब्धकर्मणां ज्ञानेन क्षयो नास्ति इति निरूपितं, यतः प्रवृत्तं तत् वर्तते। प्रवृत्तस्य प्रारब्धकर्मणः ज्ञानेन निवृत्तिर्न भविष्यति। तर्हि उपभोगेन तस्य क्षपणं वक्तव्यम्। एवञ्च
उपभोगरूपं निमित्तं पूर्वं वर्तते। इदानीं यदि संसारः तस्य नास्ति, देहधारणम् इत्यादिकं नास्ति, तर्हि उपभोगः न भवति, सुखदुःखभोगं सः कर्तुं न प्रभवति। शरीरधारणे सति शरीरं कथञ्चित् आत्मत्वेन अभिमन्यते चेदेव सुखदुःखादिसंसारः तस्य भवति। सुखदुःखादिसंसारे सत्येव उपभोगेन प्रारब्धकर्मक्षयः वक्तव्यः। अतः उपभोगार्थं तस्य किञ्चित् ईषत् संसारानुवृत्तिः वक्तव्या। यथा द्वितीयश्चन्द्रो नास्ति इति मिथ्यात्वनिश्चयानन्तरमपि किञ्चित् कालं द्वितीयचन्द्रानुवृत्तिः, तद्वत् सर्वमिथ्यात्वनिश्चये सत्यपि इतरस्य सर्वस्य नाशेपि उपभोगनिमित्तभूतानां नाम उपभोगार्थं शरीरादीनाम् अनुवृत्तिः अङ्गीक्रियते मिथ्यात्वनिश्चये सत्यपि। तदेव उच्यते निमित्ताभावात् उपभोगशेषक्षपणं हि तत्र अनुवृत्तिनिमित्तम् न च तादृशमत्र किञ्चिदस्ति। मोक्षकाले तु तथा निमित्तं किमपि नास्ति, येन भ्रमानुवृत्तिः अत्रापि स्यात्। ननु अपरः कर्माशयः अभिनवम् उपभोगम् आरप्स्यते। भवतु आरब्धकर्मक्षयः उपभोगेन नष्टः भवतु, प्रारब्धकर्मातिरेकेण अन्यः कश्चन कर्माशयः वर्तते, तेनैव उपभोगो भविष्यति। एवञ्च उपभोगार्थं पुनः देहधारणादिसंसारः अपेक्षते एव, निमित्तमस्ति इति मोक्षकालेपि वक्तुं शक्यते चेन्न तस्य दग्धबीजत्वात्। एवञ्च यथा भर्जनानन्तरं दग्धबीजं पुनः नूतनम् अङ्कुरम् उत्पादयितुं न प्रभवति, तथा निखिलमपि कर्म नाम प्रारब्धकर्म व्यतिरिक्तं सर्वमपि कर्म दग्धबीजमस्ति। दग्धबीजत्वादेव नूतनम् उपभोगम् आरब्धुं न प्रभवति। अतः उपभोगाभावात् उपभोगनिमित्तभूतानां देहधारणादीनाम् अपेक्षा नास्ति। एवञ्च मोक्षकाले देहधारणादि संसारः नैव भविष्यति इति। मिथ्याज्ञानावष्टम्भं हि कर्मान्तरं देहपाते उपभोगान्तरम् आरभते। तच्च मिथ्याज्ञानं सम्यग्ज्ञानेन दग्धम् इत्यतः साध्वेतत् आरब्धकार्यक्षये विदुषः कैवल्यम् अवश्यं भवति। किञ्च इदमस्माभिः पूर्वं चिन्तितं खलु, ज्ञानाज्ञानयोः साक्षात् विरोधः वर्तते। एवञ्च ज्ञानाज्ञानयोः साक्षात् विरोधात् ज्ञानेन मिथ्याज्ञानं नाम मूलाज्ञानं निवृत्तं। मूलाज्ञानस्य निवृत्तौ मूलाज्ञान आश्रितानां कर्मणामपि सर्वेषां नाशः भवति, प्रारब्धकर्म केवलं विहाय। फलबलात् प्रारब्धकर्म तिष्ठति इति अस्माभिः कल्पितम्। एवञ्च फलबलात् श्रुतिबलाच्च प्रारब्धकर्म विहाय अन्यत् सर्वम् अज्ञानाश्रितं कर्म अज्ञानस्य निवृत्तौ निवृत्तं भवति इति तत्र निर्णयः कृतः। एवञ्च अवष्टम्भकस्य नाम आधारभूतस्य अज्ञानस्य अभावात् तत्र अन्यत् किञ्चित् कर्म नास्ति। अज्ञाने सति तु अज्ञानमाश्रित्य विद्यमानं कर्म देहपातानन्तरं नूतनम् उपभोगान्तरं पुनः प्रारम्भं करिष्यति इति वक्तुं शक्यते, किन्तु प्रकृते तथा नास्ति, अज्ञानस्य नष्टत्वात्। इत्यतः साध्वेतत् आरब्धकार्यक्षये विदुषः कैवल्यम् अवश्यं भवति इति। इत्यनेन इदम् अधिकरणं समाप्तं भवतु। अत्र अस्मिन् अधिकरणे वा अथवा अस्मिन् पादे कोऽपि विचारः अनवगतः सन्दिग्धः वर्तते चेत् पृच्छतु, अन्यत्र वा कुत्रापि। नास्ति आचार्य। अग्रे गच्छामो वा? आमाम्। भवतु। इदानीं चतुर्थाध्यायस्य द्वितीयपादः इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्री गोविन्दभगवत् पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ शारीरकमीमांसासूत्रभाष्ये चतुर्थाध्यायस्य प्रथमः पादः। द्वितीयः पादः। अथ अपरासु विद्यासु फलप्राप्तये देवयानं
पन्थानम् अवतारयिष्यन् प्रथमं तावत् यथाशास्त्रम् उत्क्रान्तिम् अन्वाचष्टे। भवतु। इदानीं द्वितीयपादस्य चतुर्थाध्याये द्वितीयपादस्य कः अर्थः, तत्र फलविषयकः विचारः खलु। फलविषयेपि तत्र देवयानमार्गः कर्ममार्गः इति मार्गद्वयं वर्तते। तत्र ज्ञायते खलु, तत्र धूम्रमार्गः दक्षिणायनमार्गः इति, एवम् उत्तरायणमार्गः देवयानमार्गः इति, अर्चिरादिमार्गः इति मार्गद्वयं प्रसिद्धम्। एवञ्च मार्गद्वये यः देवयानमार्गः वर्तते, अर्चिरादिमार्गः, तस्य निरूपणम् अत्र क्रियमाणं वर्तते। तदर्थम् उपक्रमरूपेण यथाशास्त्रम् उत्क्रान्तिक्रमः निरूप्यते। उत्क्रमणानन्तरमेव खलु देवयानं वा अथवा स्वर्गयानं वा पन्थानं गृहीत्वा गच्छति। अतः प्रथमतः उत्क्रान्तिः कथं भविष्यति इति निरूपणीयं भवति। तदिदानीं निरूप्यते। समाना हि विद्वदविद्वत् पुरुषोः उत्क्रान्तिः इति वक्ष्यति। उत्क्रान्तिः विद्वदविद्वत् पुरुषयोः उभयोरपि समानम्। अत्र विद्वत् शब्देन ब्रह्मज्ञानी नाभिप्रेतः, किन्तु उपासकः अभिप्रेतः। यः देवयानम् अर्चिरादिमार्गं पन्थानं गृहीत्वा गच्छति सः विद्वान् उपासकः इत्यभिप्रेत्य। अविद्वान् इत्युक्तौ केवलं कर्म यः करोति उपासनां विहाय स्वर्गं गत्वा पुनः प्रत्यागच्छति सः अविद्वान् कर्मी अत्र अभिप्रेतः। ज्ञानी अज्ञानी इति नास्ति। उपासकः केवल कर्म साधकः कर्मी इति। एवं रीत्या अत्र विभागः। एवञ्च समाना हि विद्वदविद्वत् पुरुषोः उत्क्रान्तिः। उत्क्रान्तिः उभयोः समानः वर्तते, उपासकस्य कर्मठस्य च। भवतु। वागधिकरणं वाङ्मनसि दर्शनात् शब्दाच्च अस्ति। प्रायणविषया श्रुतिः। प्रायणं नाम मरणं, तद्विषया श्रुतिः एवं वर्तते। अस्य सौम्य पुरुषस्य प्रयतः नाम प्रयतः म्रियमाणस्य पुरुषस्य वाङ् मनसि सम्पद्यते। वाक् मनसि सम्पद्यते। मनः प्राणे, प्राणस्तेजसि, तेजः परस्यां देवतायाम् इति एकः क्रमः तत्र निर्दिष्टः छान्दोग्ये। किमिह वाचः एव वृत्तिमत्याः मनसि सम्पत्तिः उच्यते उत वाग्वृत्तेः इति विषयः। विषयः नाम संशयः। विषयः नाम अत्र कथ्यमानः विषयः इति। विषयः इति शकारस्य प्रयोगे संशयः इत्यर्थः। एवञ्च अत्र संशयः कः? वाक् मनसि सम्पद्यते इत्यत्र वृत्तिमती वाक् या वर्तते वागिन्द्रियं, वागिन्द्रियस्य साक्षात् मनसि लयः उच्यते वा अथवा वाग्वृत्तेः वृत्तिमात्रस्य मनसि लयः उच्यते वा इति संशयः। तत्र वागेव तावत् मनसि सम्पद्यते इति प्राप्तं। यतः यथाश्रुतार्थः तथैव वर्तते। वाक् मनसि सम्पद्यते इति साक्षात् श्रूयते, अतः वागेव मनसि सम्पद्यते इति प्राप्तं पूर्वपक्षः। तथा हि श्रुतिरनुगृहीता भवति। श्रुतेः आनुकूल्यं तदा एव भवितुमर्हति। इतरथा हि लक्षणा स्यात्। मुख्यार्थं त्यक्त्वा वाग्वृत्तिः मनसि लीना भवति इति गौणार्थः वक्तव्यः। स तु न युक्तः। श्रुतिलक्षणा विषये श्रुतिर्न्याय्या न लक्षणा। इदानीं श्रुतिः नाम मुख्यार्थः। मुख्यार्थग्रहणं कर्तव्यं वा लक्ष्यार्थग्रहणं कर्तव्यं वा इति सन्देहे सति मुख्यार्थस्यैव ग्रहणं कर्तव्यम्। एवञ्च प्रकृतिपि मुख्यार्थग्रहणं कृत्वा लक्ष्यार्थः त्यज्यते च। वागिन्द्रियमेव साक्षात् मनसि सम्पद्यते, तस्मात् वाच एव अयं मनसि प्रलयः इति पूर्वपक्षः। एवं प्राप्ते ब्रूमः वाग्वृत्तिः मनसि सम्पद्यते इति। वृत्तेरेव तत्र लयः, न तु वागिन्द्रियस्य साक्षात्। कथं वाग्वृत्तिः व्याख्यायते? यावता वाङ्मनसि इत्येव आचार्यः पठति। आचार्यः पठति इत्युक्तौ तत्र पाठक्रमः वर्तते खलु, मम गुरुपरम्परा।
गुरुपरम्परायां पाठक्रमे किमस्ति? अस्य प्रयतो वा अस्य सौम्यपुरुषस्य प्रयतः वाग्वृत्तिर्मनसि सम्पद्यते इति पाठो नास्ति। वाग्मनसि सम्पद्यते इत्येव आचार्यः वदति, गुरुः शिष्यं पाठयति। तर्हि तं विहाय, पाठं विहाय, मुख्यार्थं विहाय कथं वाग्वृत्तेः इत्युच्यते इति संशयः। यावता वाङ्मनसि इत्येव आचार्यः पठति, सत्यमेतत्। पठिष्यति तु परस्तात् अविभागो वचनात्। किञ्च अत्र आचार्यः पठति इत्यस्य वाङ्मनसि दर्शनात् शब्दाच्च इति वर्तते। वाक् मनसि इति वाक् शब्दः एवं मनश्शब्दश्च साक्षादत्र प्रणीतः आचार्येण बादरायणेन। एवञ्च बादरायणं वचनं दृष्ट्वा किं ज्ञायते? वाक् वागेव साक्षात् मनसि सम्पद्यते इत्येव खलु निर्णयः ज्ञायते। तर्हि इदानीं श्रुत्यर्थस्य लक्षणा वक्तव्या, एवं अत्र श्रुतिवाक्यस्य लक्षणा वक्तव्या, सूत्रवाक्यस्यापि इदानीं लक्षणा वक्तव्या। वाक् इत्यस्य वाग्वृत्तिः इति। इदानीं सूत्रवाक्यस्य पुनः लक्षणा कुतः इत्युक्तौ आचार्याणाम् अयमेव अभिप्रायः वर्तते। एतदर्थमेव अविभागो वचनात् इति अग्रे सूत्रम् आगमिष्यति। तत्रैव अस्माभिः स्पष्टं ज्ञातुं शक्यते तस्य अस्य च कः सम्बन्धः इति। एवञ्च अविभागो वचनात् इति उत्तरसूत्रदृष्ट्या अत्र तु वाग्मनसि इत्यत्र वाक्शब्दस्य वाग्वृत्तिः इत्येव अर्थः स्वीकार्यः इति भवतु। तस्मादत्र वृत्त्युपदेशमात्रं विवक्षितम् इति गम्यते। तत्त्वप्रलये विवक्षायां तु सर्वत्रैव अविभागसाम्यात् किं परत्रैव विशिंष्यात् अविभागः इति भवतु। तत्र अत्र सन्दर्भागतः इति वदामि। अविभागो वचनादिति अग्रे अत्रैव अग्रे आगमिष्यति। तत्र किम् अभिप्रेयते इत्युक्तौ ब्रह्मज्ञानिनां विषये, नाम उपासकानां विषये नास्ति, ब्रह्मज्ञानिनां विषये अविभागः नाम प्रलयः एव भवति इन्द्रियादीनां। नाम ब्रह्मज्ञानिनः यदा मरणं भवति तदा, नाम तत्र वाक्यद्वयं भवति। किमिति इदमस्ति खलु, क्वचित् भवतु, विचारं तत्रैव कुर्मः। अत्र अयं विशेषः उच्यते, इतरेषाम् उपासकानां वा भवतु कर्मिणां वा भवतु इन्द्रियाणां लयः न भवति। इन्द्रियाणि तथैव तिष्ठन्ति किन्तु कार्यं न कुर्वन्ति। ब्रह्मज्ञानिनः विषये तथा नास्ति। ब्रह्मज्ञानी यदा मृतो भवति तदा तदीय इन्द्रियाणां स्वरूपतः लयः। एवञ्च इन्द्रियाणां स्वरूपतः लये सति अस्य नाम अत्रैव समवनीयन्ते, अस्य इन्द्रियाणि अत्रैव लयं प्राप्नुवन्ति, तदा अयम् अत्रैव मुक्तो भवति। अस्य गन्तव्यापेक्षा नास्ति। एवञ्च उपाधिवशात्, इन्द्रियादि उपाधिवशात् अयं परिमितः सञ्जातः। इदानीम् इन्द्रियाणां लये सति अयम् अपरिमितः ब्रह्मस्वभावः सम्पद्यते। नाम अत्र उपाधिप्रविलयमात्रं क्रियते, अयं मुक्तो भवति इति विचारः। एवञ्च अविभागो वचनात्, वचनबलात् इन्द्रियाणां वागादीनां लयः अविभागः इति तत्र उच्यते अग्रे। एवञ्च तदृष्ट्या यदि आलोचयामः तर्हि प्रकृते किं वक्तव्यं? वागिन्द्रियस्य मनसि लयः यदि अभिप्रेतः तर्हि तत्र अविभागः, ज्ञानिनां विषये अविभागः इति पृथक् न वक्तव्यम्। एतेषाम् उपासकानामपि विषये इदानीम् उपासकानां कर्मिणाम् उभयेषां विषये मिलित्वा खलु चिन्ता। एवञ्च एतेषां नाम उपासकानां कर्मिणाम् अपि यदि वागिन्द्रियं मनसि लयं प्राप्नोति, इन्द्रियाणां लयः यदि भविष्यति, तर्हि ज्ञान्यपेक्षया, ब्रह्मज्ञान्यपेक्षया अत्र विशेषः कोऽपि नास्ति। ब्रह्मज्ञानिनः इन्द्रियलयौ भवति, एतेषां लयो न भवति इति न वक्तव्यं। किन्तु आचार्यः अग्रे तथा वदिष्यति। अतः तादृशं सूत्रं मनसि निधाय
अत्र वाङ्मनसि सम्पद्यते इति वाक्शब्दस्य वृत्तौ लक्षणा स्वीकार्या। अयं विषयः आचार्य पृच्छतु। अत्र वाङ् मनसि यदुक्तं तत्र लयः भवति ब्रह्मज्ञानिनां, कुत्र लयः भवति? ब्रह्मज्ञानिनां कुत्र लयः इति वा? हा, ब्रह्मज्ञानिनाम् आत्मनिलयः इत्येव अभिप्रायः। इतरेषां तु अविद्यायां वा? इतरेषां किं भवति, लयः न भवति। वस्तुदृष्ट्या यदि पश्यामः तत्र किं भवति, अस्माकं स्थूलं यद्यद् दृश्यते इदं सर्वं शरीरं, शरीरस्य अवयवम्, अस्य इन्द्रियम् इति नाम नास्ति। चक्षुषा अन्तः किञ्चित् सूक्ष्मं द्रव्यं भवति, तस्यैव इन्द्रियसंज्ञा। एवञ्च वागिन्द्रियमपि अत्र परिदृश्यमानं मुखं नास्ति, मुखस्य अन्तः शक्तिः काचन वर्तते, किञ्चित् द्रव्यमित्येव चिन्तयतु, तस्यैव वागिन्द्रियम् इति नाम। इदानीं किं भवति, मरणकाले इदं वागिन्द्रियं कुत्रापि लयं न प्राप्नोति, लिङ्गशरीरे तथैव तिष्ठति। अतः वदन्ति खलु लिङ्गशरीरं स्थूलं देहं विहाय देहान्तरं गृह्णाति, तदा दशेन्द्रियाणां तत्र स्थितिर्वर्तते। एवञ्च मरणकाले अज्ञानिनां नाम उपासकानां भवतु कर्मिणां भवतु इन्द्रियाणां लयो न भवति। पंचप्राणमनोबुद्धि दशेन्द्रिय समन्वितं अपञ्चीकृतभूतोत्थं सूक्ष्माङ्गं भोगसाधनम् इति वर्तते, तत् तथैव तिष्ठति मरणकाले, तस्य लयो न भवति। पृच्छतु। महोदय अवगतम्। अवगतं खलु, विषयः अवगतः? आमाम्। एवञ्च अज्ञानिनां विषये लयः कोऽपि नास्ति, ज्ञानिनामेव लयः इति अग्रे निरूपयिष्यति आचार्यः, बादरायणः आचार्यः एव। एवञ्च तदनुसारेण अत्र किं कर्तव्यं, वाङ् मनसि सम्पद्यते इत्यत्र वागिन्द्रियस्य स्वरूपतः मनसि लयः इति न वक्तव्यं। वाग्वृत्तेः, वृत्तिः नाम व्यापारः, वाग्व्यापारस्य केवलस्य लयः इति वक्तव्यं। भवतु अग्रे तस्य अर्थः स्पष्टीभविष्यति इति। तस्मादत्र वृत्त्युपदेशमात्रं विवक्षितम् इति गम्यते। तत्त्वप्रलयविवक्षायां तु सर्वत्रैव अविभागसाम्यात् किं परत्र विशिंष्यात् अविभागः इति। परत्र नाम तत्र अग्रे ज्ञानिनां विषये कुतः विशेषः वक्तव्यः, न वक्तव्यः खलु, सर्वेषां प्रलयः भवति, ज्ञानिनां विशेषतः किमपि न भवति। एवञ्च वाग्वृत्तिः पूर्वम् उपसंह्रियते मनोवृत्तौ अवस्थितायाम् इत्यर्थः। अत्रैव निरूपणं भवति, नाम किमपि नास्ति। इदानीं म्रियमाणः कश्चन मनुष्यः भवति खलु, प्रथमतः किं भवति, तस्य वाग्व्यापारः निरुद्धः भवति, किन्तु मनः वृत्तिमदेव भवति, नाम मनःकार्याणि प्रचलन्ति, किन्तु वाग्व्यापारः निरुद्धो भवति। सः भाषितुं न प्रभवति, किन्तु आलोचितुं प्रभवति, सर्वं ज्ञातुं प्रभवति, आलोचनादिकं तस्य शक्यते। एवञ्च क्रमेण एकैकस्य इन्द्रियस्य तत्र निरोधः शक्तिलयः अस्माभिः दृश्यते खलु। एवञ्च तदेव अत्र उच्यते किमिति, एवञ्च वाग्वृत्तिः प्रथमम् उपसंह्रियते मनोवृत्तौ अवस्थितायाम्। एवञ्च मनसि वागिन्द्रियस्य लयो नाम मनः व्यापारं करोति, तस्यामेव अवस्थायां वाग्व्यापारस्य उपरमः भवति इत्येव तत्र अर्थः अभिप्रेतः। भवतु अयमर्थः कथं वक्तव्यः, कुतः लक्षणा स्वीकार्या खलु, युक्तिः कापि वर्तते वा इत्युक्तौ दर्शनात् दृश्यते हि वाग्वृत्तेः पूर्वोपसंहारः मनोवृत्तौ विद्यमानायामेव वाग्वृत्तेः उपसंहारः लोके दृष्टः, न तु वाचः एव वृत्तिमत्याः मनसि उपसंहारः केनचिदपि द्रष्टुं शक्यते। तथा केनापि न दृष्टं, वागिन्द्रियं गत्वा स्वरूपतः मनसि लयं प्राप्नोति इति, तत्र युक्तिः कापि नास्ति। इदानीं घटस्य लयः कुत्र भवति, मृत्पिण्डे भवति, मृदिलयो भवति। कुतः, मृत् प्रकृतिः घटस्य। एवं सर्वमपि कार्यजातं तत्तत् प्रकृतौ तत्तदुपादाने लयं प्राप्नोति। इदानीं वागिन्द्रियस्य
मनः उपादानमिति क्वापि प्रसिद्धिर्नास्ति। तर्हि कथं वागीन्द्रियस्य मनसि लयः स्यात्? अतः मनोवृत्तौ विद्यमानायामेव वाग्वृत्तेः उपरमः इत्येव अर्थः वक्तव्यः। अयं तु विषयः लोके दृश्यते सर्वेषां म्रियमाणानां मनस्युपसंहारः। ननु श्रुतिसामर्थ्यात् वाच एवायं मनस्यप्ययः युक्तः इत्युक्तं नेत्याः अतत् प्रकृतित्वात्। अस्माभिः चिन्तितं खलु तदेव उच्यते। इदानीं श्रुतिबलात् भवतु एतादृशविषयेषु दर्शनापेक्षा नास्ति। इदानीं ब्रह्म जगत्कारणमिति अस्माभिः दृष्टं वा? नास्ति। श्रुत्या उक्तम् इति कृत्वा तथा स्वीक्रियते। ब्रह्म जगत्कारणमिति केन दृष्टं, केनापि न दृष्टं, श्रुत्युक्तत्वादेव गृहीतम्। एवमेव मनसि वागिन्द्रियस्य लयः इत्यत्रापि श्रुतिबलादेव गृह्यते इत्युक्तो न अतत् प्रकृतित्वात् तस्य तत्प्रकृतित्वाभावात् इति। यस्य हि यतः उत्पत्तिः तस्य तत्र प्रलयः न्याय्यः खलु। मृदीव शरावस्य शरावः मृत्तः उत्पद्यते, मृत्सकाशात् उत्पद्यते, अतः तत्रैव लयं प्राप्नोति। न च मनसः सकाशात् वाग् उत्पद्यते, तथा नास्ति। इत्यत्र किञ्चित् प्रमाणम् अस्ति। वृत्युद्भव अभिभवौ तु अप्रकृतिसमाश्रयावपि दृश्येते। इदानीं कार्योपरमः कार्योद्भवः इति तु इत्यत्र तु उपादानापेक्षा नास्ति। इदानीं क्वचिदेवं भवति। इदानीं परीक्षायां कश्चन शिष्यः परीक्ष्यः तत्र स्थित्वा किञ्चित् वदति। तत्र झटिति गुरुः आगच्छति। यदा गुरुः आगच्छति तदा तस्य वाग्व्यापारः निरुद्धः भवति। सः किमपि वक्तुं न प्रभवति भीत्या। यदा पुनः गुरुः ततः गच्छति निर्गच्छति तदा पुनः झटिति सर्वम् आगच्छति। नाम अत्र गुरुः अस्य वाग्व्यापारस्य उपादानं नास्ति। तथापि गुरुः आगच्छति चेत् वाग्व्यापारः निरुध्यते, सः गच्छति चेत् पुनः आगच्छति इति इत्यादिकं लोके दृश्यते खलु। एवञ्च प्रकृतिसमाश्रयणं विनैव अन्यस्य व्यापारनिरोधोद्भवौ दृश्येते। लोके बहुत्र एवं दृश्यते। अतः मनसि मनोवृत्तौ विद्यमानायामेव वाग्वृत्तेः लयः इत्येव अर्थः तत्र वक्तव्यः भवति। अप्रकृतिसमाश्रया वृत्युद्भव अभिभवौ तु अप्रकृतिसमाश्रयावपि दृश्येते। पार्थिवेभ्यो हि इन्धनेभ्यः तैजसस्य अग्नेः वृत्तिरुद्भवति, अप्सु च उपशाम्यति। स्पष्टमस्ति। इदानीं पार्थिवं यत् इन्धनं तादृश इन्धनमादाय अग्नेः वृत्त्युद्भवः। अद्भ्यश्च तत्र वृत्त्युपशान्तिः। यदा अपां तत्र स्थापनं क्रियते तदा तु वृत्तिनाशः भवति। एवं प्रकृतिसमाश्रयणं विनैव इदं दृश्यते। कथं तर्हि अस्मिन् पक्षे शब्दः वाङ् मनसि सम्पद्यते इति? अतः उच्यते शब्दाच्च। शब्दोऽपि अस्मिन् पक्षे अवकल्पते वृत्तिवृत्तिमतोरभेदोपचारात् इति। शब्दाच्च नाम शब्दाच्च उपपद्यते अस्मिन् अर्थे। नाम वाङ् मनसि दर्शनात् शब्दाच्च इति वर्तते खलु। वाङ् मनसि इत्यत्र वाग्वृत्तेरेव उपरमः इत्येव वक्तव्यं। कुतः? दर्शनात्। लोके तथा दर्शनात्। शब्दाच्च नाम शब्दादपि अयमर्थः उपपादयितुं शक्यते। कथं? वृत्तिवृत्तिमतोः अभेदोपचारात्। इदानीम् इदमस्ति अङ्गुलीकम्। अङ्गुलीकं नाम सुवर्णस्य विकारः, किन्तु किमुच्यते? इदं सुवर्णम् इत्युच्यते वा न वा? एवञ्च वृत्तिवृत्तिमतोः अभेदोपचारः बहुत्र दृश्यते। एवञ्च तादृश वाग्वृत्त्योः अभेदोपचारं कृत्वा अत्र श्रुतौ वाक् इति प्रयोगः वर्तते। वाग्वृत्तिः इत्येव तत्र अभिप्रायः इति ज्ञातव्यं भवतु। अत एव च सर्वाण्यनु
तस्मादुपशान्ततेजाः पुनर्भवमिन्द्रियैर्मनसि सम्पद्यमानैः इति प्रश्नोपनिषदि वाक्यम् इत्यत्र अविशेषेण सर्वेषामेव इन्द्रियाणां मनसि सम्पत्तिः श्रूयते तत्रापि अत एव वाचः इव चक्षुरादीनामपि सवृत्तिके मनसि अवस्थिते वृत्तिलयोपदर्शनात् तत्त्वप्रलया सम्भवात् शब्दोपपत्तेश्च वृत्तिद्वारेणैव सर्वाणि इन्द्रियाणि मनः अनुवर्तन्ते इत्येव अर्थः वक्तव्यः। अत्रापि किमुच्यते उपशान्ततेजाः अस्य तेजः उपशान्तो भवति तत्र किं भवति इन्द्रियैः मनसि सम्पद्यमानैः पुनर्भवमिति अन्यत्र अन्वयः भवतु एवञ्च मनसि सम्पद्यमानैः इन्द्रियैः इत्यनेन सर्वेषाम् इन्द्रियाणां मनसि लयः अत्र ज्ञायते किन्तु मनसि स्वरूपतः लयः वक्तुं न शक्यते इति कृत्वा मनोवृत्तौ विद्यमानायामेव इतरेषाम् इन्द्रियाणां वृत्त्युपरमः इत्येव तत्र अभिप्रेतः इति ज्ञातव्यः उक्तयुक्तिबलादेव शब्दोऽपि अत्र उपपद्यते वृत्तिवृत्तिमतोरभेदोपचारेण सर्वेषां करणानां मनस्युपसंहार विशेषे सति वाचः पृथक् ग्रहणं वाङ्मनसि सम्पद्यते इति उदाहरणानुरोधेन भवतु अत एव च सर्वाण्यनु इति पृथक् सूत्रं रचितम् अत्र पृथक् सूत्ररचनापेक्षा कुतः प्रथमसूत्रे एव वागिति विशेषं निष्कास्य सर्वाणि इन्द्रियाणि सर्वेन्द्रियवृत्तीनि मनसि दर्शनात् शब्दाच्च इत्येव सूत्रं भवतु तत्र प्रथमतः वागिन्द्रियविषये विचारः कृतः तदनन्तरं सर्वाणि इन्द्रियाणि इति आदाय पुनः सर्वेन्द्रियविषये विचारः उच्यते कुतः द्विवारं कुतः एकदा एव सर्वेन्द्रियविषयकः विचारः भवतु इत्युक्तौ तत्र उदाहृतं वाक्यं वर्तते खलु छान्दोग्यवाक्यं तादृश छान्दोग्यवाक्य स्मरणं यथा स्यात् तदनुरोधेन वाङ्मनसि इत्युक्तं वाङ्मनसि शब्दात् वाङ्मनसि दर्शनात् शब्दाच्च इति श्रवणेन अस्माकं बुद्धौ आगच्छति वाङ्मनसि सम्पद्यते मनः प्राणे प्राणस्तेजसि इति वाक्यम् अतः उदाहृतश्रुत्यनुरोधेन तस्य श्रुतिवाक्यस्य स्मरणं भवतु इत्यालोचनया वाङ्मनसि इति वागिन्द्रियमेव केवलम् आदाय प्रथमतः विचारः कृतः तदनन्तरं तस्यैव न्यायस्य अतिदेशः इतरेष्वपि इन्द्रियेषु क्रियते इति अतएव उक्तं खलु वेदान्तवाक्यकुसुमग्रथनार्थत्वात् सूत्राणाम् एतानि सूत्राणि वेदान्तवाक्यकुसुमग्रथनार्थानि इति वेदान्तवाक्यरूपकुसुमानां ग्रथनार्थमेव सूत्राणि अत्र न तु पृथक् नूतनम् अर्थम् अत्र व्युत्पादयितुं नास्ति इति पूर्वमेव उक्तं खलु अतः श्रुत्यनुरोधेनैव अत्र सूत्ररचना वैयाकरणानामिव अस्माकम् अत्यन्तलाघवापेक्षादिकं किमपि नास्ति ईषदिव गौरवं भवति चेदपि चिन्ता नास्ति भवतु इदम् अधिकरणं समाप्तम् अग्रे गच्छामि सन्देहः भवति चेत् पृच्छतु भवतु अग्रे गच्छामः आमाचार्य मनोधिकरणं तन्मनः प्राण उत्तरात् तत्रैव वाङ्मनसि सम्पद्यते इति वर्तते खलु तदनन्तरं मनः प्राणे प्राणस्तेजसि इति वर्तते इदानीं मनः प्राणे इत्यत्र पुनः विचारः क्रियते समधिगतमेतत् वाङ्मनसि सम्पद्यते इत्यत्र वृत्तिसम्पत्तिरेव विवक्षिता इति अथ यदुत्तरं वाक्यं मनः प्राणे इति किमत्रापि वृत्तिसम्पत्तिरेव विवक्ष्यते उत वृत्तिमत् सम्पत्तिः वृत्तिमतः मनसः सम्पत्तिर्वा अथवा केवलायाः मनोवृत्तेः उपरमः इत्यभिप्रेतो वा इति विचिकित्सायाम् इति संशये सति वृत्तिमत् सम्पत्तिरेव अत्र इति प्राप्तं श्रुत्यनुग्रहात् पूर्ववदेव वृत्तिमत् सम्पत्तिः श्रुत्यनुग्रहात् इति तत्प्रकृतित्वोपपत्तेश्च अत्र अभ्यधिका शङ्का वर्तते वस्तुतः नूतनाधिकरण अपेक्षा कुतः
उक्ताधिकरणे एव सर्वम् उक्तं खलु, पूर्वाधिकरणे एव सर्वम् उक्तं खलु इत्युक्तौ तथा नास्ति। पूर्वं श्रोत्रादीनाम् इन्द्रियाणां मनः उपादानं प्रकृतिः नास्ति। अत्र तु मनसः प्राणः प्रकृतिः इति क्वचित् अवगम्यते, क्वचित् श्रूयते। पश्यतु, तत् प्रकृतित्वोपपत्तेश्च तथा हि अन्नमयं हि सौम्य मनः आपोमयः प्राणः तेजोमयी वाक् इति वर्तते। भवतु इति अन्नयोनि मनः आमनन्ति। मनः अन्नयोनि नाम अन्नं योनिः यस्य तत् अन्नप्रभवं मनः। तत्र किमस्ति? अन्नमयं सौम्य अन्नमयम् इत्यत्र मैट् शब्दः विकारार्थकः, अन्नविकारं मनः इति। नाम यद् अन्नम् अस्माभिः स्वीक्रियते तद्वशादेव मनसः अवयवोपचयः भवति। एवञ्च अन्नविकारत्वं मनसः अवगम्यते। अब्योनिञ्च प्राणम्। अब्योनिञ्च प्राणम्। प्राणस्य योनिः कः वर्तते? जलम्। अन्नमयं हि सौम्य मनः आपोमयः प्राणः। प्राणस्य योनिः प्रकृतिः अप् जलम् इति ज्ञायते। सम्यक्। तदनन्तरं पश्यतु, आपश्चान्नमसृजन्त इति श्रुतिः। नाम इदमस्ति खलु, आत्मन आकाशसम्भूतः आकाशाद् वायुः वायोरग्निः अग्नेरापः अद्भ्यः पृथिवी पृथिव्या औषधयः ओषधीभ्योऽन्नम् इति। तत्र अद्भ्यः सकाशादेव पृथिव्यादिक्रमेण अन्नस्य उत्पत्तिर्वर्तते। किञ्च क्वचित् साक्षात् श्रुतिश्च वर्तते अद्भ्यः सकाशात् अन्नम् उत्पद्यते इति। एवञ्च अतश्च यन्मनः प्राणे प्रलीयते अन्नमेव तदप्सु प्रलीयते इति। अन्नं हि मनः आपश्च प्राणः प्रकृतिविकारयोरभेदात्। भवतु। इदानीं किमस्ति? प्रकृतिविकारयोः अभेदोपचारः वर्तते। अस्माभिः इदानीं चिन्तितं खलु, सुवर्णमिति प्रकृतिः, अङ्गुलीयकमिति विकृतिः। अनयोः अभेदोपचारो वर्तते सुवर्णम् इति। सर्वमिदं सुवर्णमेव इति। एवमेव इदानीम् अत्र पश्यतु, अन्नस्य विकारः मनः, अन्नस्य विकारं मनः, अपां विकारः प्राणः। एवञ्च मनः नाम अन्नमेव, प्राणो नाम जलमेव। इदानीं जलस्य अन्नस्य च परस्परं प्रकृतिविकृतिभावो वर्तते। अतः मनसः प्राणे लयः इत्युक्तौ अन्नस्य जले लयः स्वप्रकृतौ लयः इत्येव उक्तं भवति। एवञ्च अन्ततो गत्वा किमागच्छति इत्युक्तौ वृत्तिमतः मनसः प्राणे लयः इत्युक्तौ पूर्वाधिकरणोक्तदोषः अत्र नागच्छति। पूर्वाधिकरणे किमुक्तः? इन्द्रियादीनां वागादीनाम् इन्द्रियाणां मनः प्रकृतिर्नास्ति, अतः अप्रकृतौ मनसि लयः वक्तुं न शक्यते इति। प्रकृते तथा नास्ति। कथञ्चित् प्राणः नाम अप्स्वरूपः प्राणः अन्नस्वरूपस्य मनसः प्रकृतिः इति वक्तुं शक्यते। अतः मनसः प्राणे लयः इति युक्तमेव इति पूर्वपक्षिणाम् आशयः। विषयः अयम् अवगतः खलु? अत्र क्लेशो नास्ति पूर्वपक्षिणाम् आशयः? नास्ति आचार्य। भवतु इति। एवञ्च प्रकृतिश्च अभेदात् एवं पूर्वपक्षे प्राप्ते ब्रूमः तदपि आगृहीत बाह्येन्द्रियवृत्ति बाह्येन्द्रियवृत्ति मनः वृत्तिद्वारेणैव प्राणे प्रलीयते इति उत्तरवाक्याद् अवगन्तव्यम्। तन्मनः इति तच्छब्दः वर्तते खलु। नाम बाह्येन्द्रियवृत्तिं स्वस्मिन्
प्रविलापितं यन्मनः स्वस्मिन् बाह्येन्द्रियवृत्तीनां प्रविलापं कृतवद्यन्मनः तन्मनः वृत्तिद्वारेणैव प्राणे लयं प्राप्नोति। कथमिदमवगम्यते? उत्तराद् वाक्यशेषात्। तत् कथमिति पश्यामः। आगृहीत बाह्येन्द्रियवृत्ति मनः वृत्तिद्वारेणैव प्राणे प्रलीयते इति उत्तरवाक्याद् अवगन्तव्यं। तथा हि सुषुप्सु सुषुप्सा मुमूर्षोश्च प्राणवृत्तौ परस्पन्दात्मिकायाम् अवस्थितायां मनोवृत्तीनाम् उपशमः दृश्यते। भवतु। इदानीं किमस्ति? सुषुप्तौ सुषुप्सा मुमूर्षा इति अत्र सन्नन्तप्रयोगः। पिपासा इत्युच्यते खलु। पिपासा नाम पातुम् इच्छा, बुभुक्षा नाम बोद्धुम् इच्छा, बुभुत्सा नाम बोद्धुम् इच्छा। तद्वत् अत्र किमुच्यते? सुषुप्सा नाम सुषुप्तौ गन्तुम् इच्छा, मुमूर्षा नाम मरणे इच्छा। यद्यपि अयमर्थः आगच्छति किन्तु अत्र इच्छा इत्यर्थः न ग्राह्यः, किन्तु म्रियमाणः इति। एवं सुषुप्तौ यः गच्छति अनिच्छार्थकसंप्रयोगः इत्युच्यते मीमांसा शब्दवत्। एवञ्च अत्र किमस्ति? यः सुषुप्तौ गच्छन्नस्ति, यः म्रियमाणः वर्तते, तस्य मनोवृत्तिलयद्वारा प्राणवृत्तेः कार्यकारित्वं दृष्टम्। तत्र अस्ति खलु। इदानीं सुषुप्तौ स्वीकरोतु। सुषुप्तौ प्राणः वर्तते, किन्तु मनः किं भवति? मनोवृत्तिः उपशान्ता भवति खलु। एवं मुमूर्षा इत्युच्यते म्रियमाणः। पश्यतु, प्रथमतः वागिन्द्रियव्यापारस्य उपरमः, तदनन्तरं तस्य आलोचनाशक्तिरपि अपगच्छति, नाम मनोवृत्तिरपि लीना भवति। केवलं प्राणमात्रावशेषः भवति म्रियमाणस्य, दृश्यते खलु। एवञ्च तथा मुमूर्षोः एवं सुषुप्सा यस्य वर्तते, नाम सुषुप्तौ यः गच्छति तस्यापि एवं दर्शनात् अवगम्यते अत्र प्राणे मनसः लयः नास्ति, किन्तु प्राणवृत्तौ विद्यमानायां मनोवृत्तेः लयः इत्येव। किञ्च तत्र उच्यते इदमस्ति खलु, न च मनसः स्वरूपाप्ययः प्राणे सम्भवति अतत् प्रकृतित्वात्। अतत् प्रकृतित्वादेव प्राणे मनसः लयः वक्तुं न शक्यते। ननु दर्शितं मनसः प्राणप्रकृतिकत्वं पूर्वम् उक्तं खलु। तत्र अन्नप्राणयोः अन्नमनसोः अप्राणयोश्च अभेदोपचारेण कथञ्चित् हैजाक् कृत्वा प्रदर्शितं खलु इत्युक्तौ नैतत् सारम्। न हि ईदृशेन प्रणाडिकेन तत्प्रकृतित्वेन मनः प्राणे सम्पत्तुमर्हति। नाम साक्षात् यद्यस्य उपादानं तस्य तत्र लयः इत्येव लोके दृष्टः। मम इदानीं एवं चिन्तयतु, इदानीं तत्र राजस्थान् मध्ये वा अन्यत्र कुत्र वा तत्र मृत्तिका सम्यक् भवति इति विचिन्त्य मया किं कृतं? ततः मृत्तिकाम् आनीय अत्र घटः निर्मितः। इदानीं घटः अत्र नष्टः। अत्र नष्टश्चेत् घटस्य कुत्र लयः भवति? अत्रस्थमृदिलयः भवति। गुजरात्तः आनीतं खलु, मृत्तिका आनीता खलु, अतः गुजरात् मृत्तिकायामेव नाम तत्र भूमावेव तस्य लयः इति वक्तुं शक्यते वा? नाम सः प्रदेशः परम्परया प्रणाड्या कथञ्चित् प्रकृतिः भवितुम् अर्हति, किन्तु साक्षात् यत् प्रकृतिर्वर्तते अत्र समीपस्थ मृत्तिका, तत्रैव घटस्य लयः वक्तव्यः खलु। लोके सर्वत्रापि प्रणाड्या यत् उपादानं तत्र लयः न दृश्यते, साक्षात् यद् उपादानं वर्तते तत्रैव लयः दृश्यते इति अत्र निर्णयः कृतः। एवमपि
अन्ने मनः संपद्यते अप्सु च अन्नम् अप्स्वेव च प्राणः। एवमपि किं स्यात्? अन्ने मनसः लयः, अप्सु च अन्नम् अप्स्वेव प्राणः इति लयप्रकारः स्यात् खलु। प्राणस्य प्रकृतिः आपः, अतः अप्सु अप्सु प्राणस्यैव लयः। अपाम् अप्सु अप्सु प्राणस्य लयः, अप्सु अन्नस्य लयः। मनसः कुत्र लयः? अन्ने एव लयः, न तु प्राणे न वा अप्सु खलु। एवमेव वक्तव्यः इति। न हि एतस्मिन्नपि पक्षे प्राणभावपरिणत अद्भ्यः मनः जायते इति किञ्चन प्रमाणमस्ति। भवतु नाम प्राणभावपरिणत एवमस्ति खलु। क्वचित् अत्रैव आत्मन आकाशसम्भूतः आकाशाद्वायुः वायोरग्निः इत्यत्र आकाशाद्वायुः इत्युक्तौ आकाशरूपेण परिणतात् ब्रह्मणः एव वायुरुत्पद्यते, वायुरूपपरिणतात् ब्रह्मणः एव अग्निरुत्पद्यते इति यथा वर्तते, तद्वत् प्राणरूपपरिणत अद्भ्यः मनः उत्पद्यते, अन्नम् उत्पद्यते इत्यत्र प्रमाणं किमपि नास्ति। अत्र तु प्रमाणमस्ति, आत्मना आकाशसम्भूतः इत्यत्र तादृशम् अर्थं वक्तुम् अस्ति खलु। नाम सेयं देवतैक्षता हन्ताहमिमास्तिस्रो देवता इत्यत्र सा अन्नमसृजत, तत्तेजो सृजत, नाम सैव देवता अन्नमसृजत, सैव देवता तेजः असृजत, सैव देवता आपः असृजत इति साक्षात् ब्रह्म प्रकृतिकत्वं श्रूयते। अतः तत्र तत्तद्भावपरिणतात् ब्रह्मणः सर्वम् उत्पन्नम् इति वक्तुं शक्यते। तेनैव सर्वं खल्विदं ब्रह्म इत्यादिकं सम्भवति। अतः तत्र प्रमाणमस्ति इति कृत्वा तथा व्याख्यानं भवतु। प्रकृते तु प्रमाणाभावात् प्राणस्वरूपपरिणतेभ्यः अद्भ्यः अन्नम् उत्पद्यते, अन्नस्वरूपपरिणतेभ्यः अद्भ्यः अथवा प्राणेन मनः उत्पद्यते इत्यत्र प्रमाणं किमपि नास्ति। तथा प्रमाणं किमपि नास्ति। तस्मात् मनसः प्राणे न स्वरूपाप्ययः। वृत्त्यप्ययेऽपि तु शब्दः अवकल्पते, शब्दः अत्रापि सम्भवति। वृत्तिवृत्तिमतोः अभेदोपचारात् इति दर्शितम्, इति पूर्वमेव दर्शितम्। भवतु। किञ्चित् दीर्घमस्ति अधिकरणम्। अत्र स्थापयामः। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि यः सर्वविद्यास्वरूपाङ्काम् शारदां प्रणमाम्यहम्। शारदां प्रणमाम्यहम्।